सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरणे त्र्यम्बिके गौरी नारायणे नमस्ते। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वाधा नमस्ते। आज हम लोग दुर्गा पाठ के 5वें अध्याय का श्लोक नंबर 17 से स्टार्ट करेंगे और 84 मतलब 84 तक करेंगे, और पहले संस्कृत में फिर बाद में हिंदी में। और हम चाहते हैं कि मेरे चैनल को आप लोग सब्सक्राइब जरूर करें और भगवान और सत्य के साथ हमेशा जुड़े रहें। सत्य के साथ आप जितना जुड़िएगा आपका जीवन उतना ही उज्जवल होता चला जाएगा। इसीलिए जीवन उज्ज्वलता का नाम है। उज्ज्वलता तभी होगा जब हम सत्य के साथ रहें। बहुत मुश्किल से हमें ये जीवन मिली है, इसको अपने धार्मिक कार्य में लगाइए, भगवान के ध्यान में लगाइए। शुरू करते हैं। या देवी सर्वभूतेषु चेतनेति विद्यते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निन्द्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु सुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चक्षारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणि मधिस्त्राणि भूतानां चाकुलेषु या भूतेषु सत्तं तस्यै व्याप्तिदिव्यो नमो नमः। कितिरूपेण या कृत्यस्मेतद् व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः। अस्तुतासुरेः सर्वं भीष्टसंश्रया तत्रासुरेन्द्रेदिनेषु सेविता करोति सा न शोभहेतुरीश्वरी शुभानि भद्राणि भ्यन्तुं चापद या साम्प्रतं जोदत दैत्या तापिते रश्माभ्रीषाः च सुरेर नमस्ते। या च स्मृता तत्क्षणमेव हन्ति न सर्वापदो भक्तिविनिर्मूर्तिभिः। ऋषिवाच एव अस्तवादियुक्तानां देवानां तत्र पार्वती अस्नातु मध्याययो तोये जुहनभ्य निपनंदनम। अर्थात हम लोगों का 84 तक पूर्ण हुआ। और कोशिश करिए कि अपने बच्चों को इसमें जुड़िए। 10-20 मिनट का रहता है, बहुत लंबा वीडियो नहीं होता है। मेरा उद्देश्य यही रहा है कि हम चीज़ों को छोटा छोटा में करें। लोगों की समय का आजकल बहुत अभाव है, लोग दिन भर जो है वीडियो पे, गेम में और बहुत सारी चीज़ में व्यस्त रहेंगे, लेकिन अपने सत्य के साथ नहीं रहेंगे। इसलिए सत्य सनातन के प्रचार प्रसार के लिए जहाँ भी सहयोग मिले ज़रूर करें, और हम नहीं करेंगे तो कौन करेगा, क्योंकि आप सभी जानते हैं धर्म एक था, एक है और एक ही रहेगा। वो सत्य सनातन है, वो सत्य है, कभी नष्ट हो नहीं सकता है। और हम लोगों की प्रभु का बहुत बड़ा कृपा है कि सत्य सनातन में हम लोगों का जन्म हुआ है। इस जन्म को जो है हम लोग और सुफल बनाएं। हम लोगों का बहुत पुण्यात्मा था, बहुत पुण्य अर्जन करने के बाद हमको भारत जैसे देश में जन्म हुआ, और जन्म के साथ साथ सत्य सनातन के लोग, मतलब उस परिवार में जन्म हुआ, सत्य सनातन से जो जानने वाले थे, समझने वाले थे, बहुत लोग तो जानते ही हैं, सब अपना अपना पूर्वज को छोड़ दिए, लेकिन हम लोग अपने पूर्वज को नहीं छोड़े हैं। इसमें हम लोग का बहुत कृति है। आप कोशिश करिए कि आपके बच्चे भी अपने पूर्वज को ना छोड़ें, इसके लिए हमेशा प्रयास करते रहें। नमस्कार।